ओम सद्गुरु काव्यकंठवासिष्ठ गणपति मुनि विरचितम् अंबिका गीतम् सेवकपातक समनं दैवं मानसवाञ्छितफलदं दैवं सज्जनरक्षणचतुरं दैवं दुर्जनमर्दनपरुषं दैवम् भास्करबिम्बे दीप्तं दैवं लोचनमध्ये सुप्तं दैवं सितकरमण्डलगुप्तं दैवं त्रिगुणितभुवनव्याप्तं दैवम् बहुशतचेटीसहितं दैवं रेणुसमष्ट्या विहितं दैवम् अम्बरसौधे निहितं दैवं भैरववदनाभिहितं दैवम् असुरुचिपद्याभूतं दैवं वसुरुद्रार्के गीतं दैवं क्षितिजलशुचिशुप्रोतं दैवं सितमतिभिः समधीतं दैवम् मृदुहृदयानां सौम्यं दैवं प्रियरूपाणां रम्यं दैवं तत्त्वज्ञानां विश्वं दैवं गुणविरुचीनां शून्यं दैवम् बालकमवने शक्त्या दैवं सम्पाद्वारा दृश्यं दैवं दोग्ध्रीमनुवरवाच्यं दैवं विदधर्विनतमसोच्यं दैवम् शैले शैले विहरद्दैवं विपिने विपिने विचरद्दैवं ग्रामे ग्रामे ख्यातं दैवं नगरे नगरे प्रथितं दैवम् परितो व्योम्नि निराकृतिदैवं स्वर्गे पौलोम्याकृतिदैवं हिमवति गौरीरूपं दैवं तनुषु प्राणाकारं दैवम् लज्जाभावो ललितं दैवं रसनाभावो भीमं दैवं दृष्टौ दृष्टौ सूक्ष्मं दैवं विषये विषये स्थूलं दैवम् स्तोत्रे स्तोत्रे मधुरं दैवं ध्याने ध्याने मदकृद्दैवं नयने नयने वरदं दैवं चरिते चरिते पूतं दैवम् आकाशामलगात्रं दैवं तारारविशशिनेत्रं दैवं व्यापकपवनश्वसितं दैवं पारावारस्वेदं दैवम् लीलानारीवेशं दैवं दिव्यहिरण्मयभूषं दैवं केषाञ्चित्कृतपोषं दैवं काशाञ्चित्कृतशोषं दैवम् पोषविधाने शीतं दैवं शोषविधाने तपनं दैवं सर्गविधाने विकसद्दैवं प्रलयविधाने मीलद्दैवम् सोमं पीत्वा पुष्टं दैवं द्विषतो हत्वा हृष्टं दैवं भुवनप्रलये शिष्टं दैवं सर्वपदार्थोत्कृष्टं दैवम् कालाचारिषु माद्यद्दैवं समयाचारिषु शान्तं दैवं योगाचारिषु पीनं दैवं ज्ञानाचारिषु लीनं दैवम् कामविरोधिकळत्रं दैवं गणपषडाननपुत्रं दैवं पापविदारिपवित्रं दैवं जयति मुनिस्तुतिपात्रं दैवम् जयति मुनिस्तुतिपात्रं दैवम् इति अंबिका गीतम्।